श्री डुण्डिराज भुजंग प्रयात स्तोत्रम्। उमाङ्गोद्भवं दन्तिवक्त्रं गणेशं भुजाकङ्कणैः शोभिनं धूम्रकेतुं गलेहारमुक्तावलीशोभितं तं नमो ज्ञानरूपं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिम् मनश्चिन्तितं कार्यमेवेषु सिद्ध्ये नमो बुद्धिकान्तं गणेशं नमस्ते। महासुन्दरं वक्त्रचिह्नं विराटं चतुर्थाभुजं चैकदन्तैकवर्णम् इदं देवरूपं गणं सिद्धिनाथं नमो भालचन्द्रं गणेशं नमस्ते। ससिन्दूरसत्कुङ्कुमैस्तुल्यवर्णः स्तुतैर्मोदकैः प्रीयते विघ्नराजः महासङ्कटच्छेदकं धूम्रकेतुं नमो गौरीपुत्रं गणेशं नमस्ते। यथा पातकच्छेदकं विष्णुनाम तथा ध्यायतां शङ्करं पापनाशः यथा पूजिते षण्मुखे शोकनाशो नमो विघ्ननाशं गणेशं नमस्ते। सदा सर्वदा ध्यायतामेकदन्तं सुसिन्दूरकं पूजितं रक्तपुष्पैः सदा चर्चितं चन्दनैः कुङ्कुमाक्तं नमो ज्ञानरूपं गणेशं नमस्ते। नमो गौरिकागर्भजापत्यतुभ्यं नमो ज्ञानरूपिण् नमः सिद्धिकान्ता नमो ध्येयपूज्याय हे बुद्धिनाथ सुरास्त्वां भजन्ते गणेशं नमस्ते। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या प्रभाते जपेन्नित्यमेकाग्रचित्तः क्षयं यान्ति विघ्नादिशः शोभयन्तं नमो ज्ञानरूपं गणेशं नमस्ते। इति श्री डुण्डिराज भुजङ्ग प्रयात स्तोत्रं सम्पूर्णम्।